श्री दुर्गा आपदुद्धार नमस्ते शरण्ये शिवे सानुकम्पे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वन्द्ये पादारविन्दे नमस्ते जगत्तारिणि दुर्गे। नमस्ते जगच्चिन्त्यमानस्वरूपे नमस्ते महायोगिनि ज्ञानरूपे नमस्ते नमस्ते सदानन्दरूपे नमस्ते जगत्तारिणि त्राहिदुर्गे अनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य बद्धस्य जन्तो त्वमेक गतिर्देवि निस्तारकर्त्री नमस्ते त्राहि दुर्गे। अरण्ये रणे दारुणे शत्रुमध्ये नले सागरे प्रान्तरे राजगेहि त्वमेका गतिर्देवि निस्तारनौका नमस्ते जगत्तारिणी त्राहि दुर्गे अपारे महादुस्तरेऽत्यन्तघोरे विपत्सागरे मज्जतां देहभाजम् त्वमेका गतिर्देवि निस्तारहेतु नमस्ते जगत्तारिणि दुर्गे नमः चण्डिके चण्डदुर्दण्डलीला समुत्खण्डिताखण्डितशेषशत्रो निस्तारबीजम् नमस्ते जगत्तारिणि दुर्गे त्वमे वाघभाव द्रुत सत्यवादी न जाता जीता क्रोधनात् इडा इडापिङ्गळ त्वं सुषुम्ना च नाडी नमस्ते जगत्तारिणि त्राहि दुर्गे नमो देवि दुर्गे शिवे भीमनाते। सरस्वत्यरुन्ध्य त्वमेघस्वरूपे विभूतिशुचिकालरात्रि सति सतीत्वं नमस्ते दुर्गे शरणमसि सुराणां सिद्धविद्याधराणां मणिमनुजपशूनां दस्युविस्त्रासितानाम् नृपतिगृहगतानां पीडितानां त्वमसि शरणमेका देवी दुर्गे प्रसीद इदं स्तोत्रं मया प्रोक्त आपदुद्धारहेतुकम् त्रिसन्ध्यमेकसन्ध्यम् वा पठनात् घोरसङ्कटात् मुच्यते नात्र सन्देहो भुवि स्वर्गे रसातले सर्व वा श्लोकमेकं वायः पठेद्भक्तिमा सदा स सर्वं दुष्कृतं त्व प्राप्नोति परमं पदम् पठनादस्य देवेशी किं न भूतले स्तवराजमिदं देवी सङ्क्षेपात्कदितं मया इति श्री दुर्गा आपदुद्धारस्तोत्र सम्पूर्णम् धन्यवादः